च। सर्वशास्त्रार्थतत्त्वज्ञ सर्वलोकोपकारक वयं चातिथयः प्राप्ता अतिथेयोऽसि सव्रता। ज्ञानदानेन संसारसागरात् तारयस्वनः कलौ कलुषचित्ता ये नराः पापरता सदा। केन स्तोत्रेण मुच्यन्ते सर्वपातकबन्धनैः इष्टसिद्धिकरं पुण्यं च दुःखदारिद्र्यनाशनम्। सर्वरोगहरं स्तोत्रं सूतनो वक्तुमर्हसि। सूत उवाच शृणुध्वं ऋषयः सर्वे नैमिषारण्यवासिनः तत्त्वज्ञास्तपसो निष्ठाः सर्वशास्त्रविशारदाः। स्वयंभुवा पुरा प्रोक्तं नारदाय महात्मने तदहं सम्प्रवक्ष्यामि श्रोतुं कौतूहलं।